गोविन्दमादिपुरुषं तमहं भजामि पादपल्लवयुगं विनिधाय कुम्भा वन्दे प्रणामसमयेश गणाधिराज विघ्नान्निहन्तु नमस्य जगत्त्रयस्य गोविन्दमादिपुरुषं तमहं भजामि अग्निर्महीगणमम्बुमरुद्दिशश्च फलास्तदात्ममनसिति जगत्त्रयाणि यस्माद्भवन्ति विभवन्ति विशन्ति यं च गोविन्दमादिपुरुषं तमहं भजामि यच्चक्षुरेश सविता सकलग्रहाणां राजा समस्तसुरमूर्तिरशेषतेजः यस्याज्ञया भवति संहृतकालचक्रो गोविन्दमादिपुरुषं तमहं भजामि धर्मोदपापनिजया श्रुतयास्तपांषि ब्रह्मादिकीटपतनमनश्चैतीवः यत्तमात्रविभवः प्रकटप्रभावः गोविन्दमादिपुरुषं तमहं भजामि यस्मिन्द्रगोपमधवेन्द्रमहोष्वकर्मा बन्धानुरूपफलभाजनमातनोति कर्माणि निग्रहति किन्तु च भक्तिभावं गोविन्दमादिपुरुषं तमहं भजामि यत्क्रोधकामसहजप्रलयादिनीति वात्सल्यमोहगुरुगौरवसेव्यभावैः सञ्चित्य तस्य सदृशं तनुमापुरे गोविन्दमादिपुरुषं तमहं भजामि श्रिया कान्ता कान्ता परमा पुरुषा कल्पतरवो ध्रुवा भूमिश्चिन्तामणि गणमयि तोयममृतं कथा गानं नाट्यं गमनम् अमिमं शिक्रियसखी चिदानन्दं ज्योति परम् अमितस्वयम् च सा यत्र क्षीराब्धि स्वपति सुरभिशयं स्मः निमेषार्धाभ्यो अप्रजति समयः भजे श्वेतदीपं तमहं दिनघोरोऽङ्गविधेयं विलन्तस्ते सन्तराक्षिविलालचनादीपे कृष्णा हरे कृष्णा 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 हरे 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 राम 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 हरे हरे कृष्णा हरे